ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये समुखचैकदन्तच्च कपिलो गजकर्णकः लम्बोदरच्च विकटो विघ्नराजो गणाधिपा धूमकेतुर्गणादिक्षपालचन्द्रो गजानना वक्रतुण्डस्फूर्तकर्णः हेरम्बस्कन्दपूर्वज षोडशैतानि नामानि पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रमे सर्वकार्येषु विघ्नस्तस्य न जायते अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरैरपि सर्वविघ्नच्चिदे तस्मै गणाधिपते नमः తొండమునేకదంతమును దోరపు బొజ్జయువామహస్తమున్ మొండుగమ్రోయు గజ్జలను మెల్లని చూపులు మందహాసమున్ కొండక గుజ్జు రూపమున కోరిన విద్యలకెల్ల నొజ్జయ్యుండెడి పార్వతీతనయ యోగి గణాధిపా నీకు మ్రొక్కెదన్ ఏకదంతం శూర్పకర్ణం గజవక్రం చతుర్భుజం पाशाङ्कुशधरं देवं ध्यायेत् सिद्धिविनायकम् उत्तमं गणनाथस्य व्रतं सम्पत्करं शुभं भक्ताभीष्टप्रदं तस्मात् ध्यायेतं विघ्ननायकं ध्यायेत्तजाननं देवं तप्तकाञ्चनसन्निभं चतुर्भुजं महाकायं सर्वाभरणभूषितं श्रीवरसिद्धिविनायकं ध्यायामि साज्यं त्रिवर्तिसंयुक्तं वह्निना द्योतितं मया गृहाणमङ्गलं दीपं ईशपुत्र नमोऽस्तु ते श्रीवरसिद्धिविनायकाय दीपं दर्शयामि सुगन्धान् सुकृतान् चैव मोदकान् घृतुपाचितान् नैवेद्यं गृह्यतां देवचनमुग्धैः प्रकल्पितान् भक्ष्यं भोजं च लेह्यं च चोप्यं पानीयमेव च इदं गृहणनैवेद्यं मया दत्तं विनायक श्रीवरसिद्धिविनायकाय महानैवेद्यं समर्पयामि पूगीफलसमायुक्तं नागवल्लीदलैर्युतं कर्पूरचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यताम् श्रीवरसिद्धिविनायकस्वामिने नमः ताम्बूलं समर्पयामि सदानन्दद विघ्नेशपुष्कलानि धनानि च भूम्यां स्थितानि भगवान् स्वीकुरुप्य विनायक श्रीवरसिद्धिविनायकाय सुवर्णपुष्पं समर्पयामि घृतवर्तिसहस्रैश्च कर्पूरसकलैस्तदा नीराजनं मया दत्तं गृहाण वरदो भव श्रीवरसिद्धिविनायकाय नीराजनं दर्शयामि नीराजनानन्तरं आचमनीयं समर्पयामि।